Please subscribe to our YouTube channel. Like and share this video. विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यम् विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यम् महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रपद्ये शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यम् महेशं करेशं परेशं सुरेशं नरेशं निरीशं रमेशं प्रपद्ये यदा वर्णयत्कर्णमूले तु काले शिवो राम रामेति रामेति कास्याम् तदेवं परं तारकं ब्रह्मरूपं भजेऽहं भजेऽहं सदा रामचन्द्रम् क्वणद्रत्नमञ्जीरपादारविन्दं क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारुपीताम्बराढ्यम् महारत्नहारोल्लसत्कौस्तुभाङ्गम् हरिन्मञ्जरी चञ्चरी लोलमूलम् शरच्चन्द्रकाश्मीरशोणाधराभम् शरच्चन्द्रकाश्मीरशोणाधराभम् समुद्यत्पतङ्गेन्दुकोटिप्रकाशम् नमद्ब्रह्मरुद्रादिकोटिररत्नस्फुरत्कान्तिनीराजिताराजिताङ्घ्रिम् हरे राम सीतापते रावणारे हरे राम सीतापते रावणारे मुरारे खगारे वरारे वरे तीरयन्तं सदा कालमेवं समारोपयन्तं समालोकयालोकयाशेषबन्धो यं घोषयन् बाहुमुद्धृत्य नित्यम् सकृत्केवलं सेवयन्नेति भीतिः तमेकं शरण्यं भजे नान्यमीशं तदाहं स्मरामि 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 असीता समेतैरकोदण्डभूषैरसौमित्रिवन्द्यैरचन्द्रप्रतापैः अलङ्केशकारैरसुग्रीवमित्रैररामाभिधेयैरलं दैवतैर्नः प्रसीद प्रसीद प्रसन्नानुकम्पिन् प्रसीद प्रसीद प्रसन्नानुकम्पिन् प्रसीद प्रसीद प्रसन्नाननाभ प्रसीद प्रसीद प्रभो रामचन्द्र प्रसीद प्रसीद प्रभो रामचन्द्र प्रसीद प्रसीद प्रचण्ड प्रताप विशुद्धं
పరం సచ్చిదానందరూపం గుణాధారమాధారహీనం వరేణ్యం మహాంతం విభాంతం గుహాంతం గుణాంతం సుఖాంతం స్వయం ధామ రామం ప్రపద్యే శివం నిత్యమేకం విభుం తారకాఖ్యం సుఖాకారమాకార శూన్యం సుమాన్యం మహేశం కరేశం పరేశం సురేశం మహేశం కరేశం పరేశం సురేశం నరేశం నిరేశం రమేశం ప్రపద్యే. ఈ విధంగా బ్రహ్మదేవుడు మహావిష్ణువును స్తుతించాడు. Please subscribe to our YouTube channel. Like and share this video.